शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। सर्वेभ्यो नमो नमः। अद्य लघुकौमुद्याः अभिनव प्रशिक्षण कार्यक्रमे भवतां सर्वेषां हार्दम् अभिनन्दनं स्वागतं च। अद्य वयं यामः विसर्गसन्धौ। विसर्गसन्धौ तावत् प्रथमं सूत्रम् अस्ति लघुकौमुद्यां विसर्जनीयस्य सः। किमस्ति? विसर्जनीयस्य सः। तो खरि परतः यदि विसर्गः अस्ति ततः परं खर् प्रत्याहारीयाः वर्णाः। खर् प्रत्याहारे के वर्णाः? तो खर् प्रत्याहारे वर्णाः के सन्ति? प्रति वर्गस्य द्वितीयवर्णाः प्रथमवर्णाः। तर्हि तो द्वितीयवर्णाः प्रथमवर्णाः अर्थात ख फ छ ठ थ च ट त क प अथ च सकारत्रयम् श श श। तो श श सा। तो त्रयः अनेन प्रकारेण त्रयोदश वर्णाः खर् प्रत्याहारे भवन्ति। ख फ छ ठ थ द्वितीयवर्ण, क प च ट त प्रथमवर्णः, अनन्तरं श षा सा इति त्रय सकारत्रयम्। अनेन प्रकारेण यदि विसर्गात् परं खरि भवति, खर् प्रत्याहारीयाः वर्णाः भवन्ति चेत् तत्र किं भवति? विसर्गस्थाने सकारादेशः सत्वं जायते। वा विसर्गस्य सकारे कृते यथा विष्णुः त्राता। यद्यपि अत्र विष्णुस् अस्ति, विष्णु तो विष्णुः अस्ति, तर्हि तत्र प्रथमैकवचने विष्णुः विष्णु इति प्रातिपदिक संज्ञायां सत्यां, ततः एक प्रथमा विभक्तौ एकवचने सु इति प्रत्यये सति अनुबन्धलोपे विष्णु स। तत्र खर्वशानयोः अनेन सूत्रेण किं जायते? विसर्गः तत्र सकारस्य स्थाने किमस्ति? तत्र तत्र विसर्गे सति विष्णुः अस्ति न? विसर्गे कृते सति विष्णुः, सकारस्य विसर्गे कृते सति परं यद्यपि सस्य तत्र ऋत्वे विसर्गे कृते सति अनन्तरं तत्र विसर्गस्य स्थाने खरि प्रत्याहारे परे तत्र विसर्जनीयस्य सः इति सूत्रेण सकारे कृते विष्णुस्त्राता इति सिद्ध्यति। अतः सूत्रम् आगच्छति वासरि। अत्रापि चिन्तनीयं वासरि। यद्यपि खर् प्रत्याहारीयाः ये वर्णाः भवन्ति तत्र तु नित्यमस्ति। नित्यत्वेन विसर्गस्थाने सकारादेशः। परं यदि तत्र श श श सकारत्रय परतः विसर्गस्थाने विकल्पेन सत्वं भवति। यथा हरिः सेते, अत्रापि हरिः सेते अस्ति, तो अत्र विसर्गः अस्ति, तो विसर्जनीयस्य सः इति सूत्रेण विसर्गस्थाने परं खर् प्रत्याहारी वर्णः अस्ति स तालव्यषकारः। तर्हि तालव्यषकारपरे तत्र विसर्गस्थाने सकारादेशे प्राप्ते परं वासरि आगच्छति। वासरि अत्र विकल्पेन भवति। एकदा शकारः भविष्यति नो चेत् विसर्गः एव स्थास्यति। तो हरिः सेते हरिष्येते, परम् अत्र एवं चिन्तनीयं शकारः कीदृक् भवेत्? यथा विष्णुस्त्राता अत्र तु दन्त्यशकारः अभवत्,
अत्र विसर्गस्थाने कीदृक्षकारः भवेत् तर्हि तदर्थम् अस्ति यथा परवर्णः तदनुगुणं तदनुसारमेव विसर्गस्थाने सकारः भविष्यति। यथा परवर्णः अस्ति तालव्यस्थानीयः तर्हि तालव्यषकारः, परवर्णः भवति चेत् दन्तस्थानीयः तर्हि दन्तषकारः, परवर्णः भवति चेत् मूर्धन्यस्थानीयः तर्हि मूर्धन्यषकारः भविष्यति इति सामान्यः नियमः। यथा हरिष्येते अत्र तालव्यषकारः अस्ति, अतः विसर्गस्थाने तालव्यषकारः एव भविष्यति परं विकल्पेन। यदि तालव्यषकारः न भवति अत्र विसर्गस्थाने विसर्जनीयस्य सः इति सूत्रेण सकारः भविष्यति और सकारः वासरीतिनेन विकल्पेन क्रियते चेत् तर्हि तथा एव भविष्यति। अर्थात् सामान्यतया विसर्गः एव भविष्यति। हरिः सेते हरिष्येते। अग्रिममस्ति सूत्रं स जुषोरुः, स जुषोरुः, स और सजुषः इति चिन्तनीयं। स जुषोरुः अत्र किमस्ति सस जुषोरु सकारस्य स्थाने और सजुस शब्दस्य सकारः कथं भवेत्? अथवा पदान्त सकार स्थाने अथवा सजुस शब्दस्य सकारः यः तस्य स्थाने रु भवति। पदान्तस्य सस्य सजुषश्च रुः स्यात्, तो पदान्त सकार स्थाने सजुस शब्दस्य सकार स्थाने रुः भविष्यति। अनेन सूत्रेण विधानं क्रियते। पदान्ते यः सकारः और सजुस शब्दस्य यः सकारः तत् स्थाने मूर्धन्यादेशः, तत् स्थाने रु इति आदेशः, तो रु भविष्यति। रेफस्यपि उच्चारणस्थानं मूर्धन् है न, मूर्धा एव अस्ति। ऋटुरषाणां मूर्धाः। तो अत्र पदान्त सकार सजुषः रुः इति अस्ति। अत्र सजुस शब्दस्य और पदान्त सकारस्य स्थाने रु आदेशः भविष्यति भवति इति नियमः। सूत्रमस्ति अतोरोरप्लुतादप्लुते, अतोरोः अप्लुतादप्लुते, प्लुतात् अतः, अतः रोः अप्लुतात् अप्लुतात् अप्लुते, अतः अत्र अस्ति न अप्लुतात् अतः, प्लुत भिन्नं यः अकारः अप्लुतात्, प्लुत भिन्नो यो अकारः, तस्मात् परस्य रु भवति कदा ततः परमपि यदि प्लुत भिन्न अकारः भवति चेत्, प्लुत भिन्न अकारः भवति चेत् तर्हि अप्लुतात् अतः परस्य रो रुः स्यात् अप्लुते इति। शिवोर्ज्यः अत्र सिद्धिः अस्ति शिवोर्ज्यः। तो अत्र किमस्ति, किं करणीयं? शिवोर्ज्यः अत्र शिवः शिवस् अर्च्यः शिव रु अर्च्यः शिवस् अत्र किं भवति? शिव सकारस्य स्थाने रु कृते अनुबन्धलोपे शिव र अर्च्यः अस्ति। शिव र अर्च्यः इति जाते सति किं भविष्यति? अत्र तत्र स जुषोरुः पदान्तस्य सस्य सजुषश्च रुः स्यात् इति भावार्थः अस्य सूत्रस्य अर्थः। तो पदान्त सकार अत्र कीदृक् किमस्ति? कुतः रु अभवत्? अत्र शिव सजुषोरु इति सूत्रेण सकारस्य रुत्वे कृते यथा शिव अस्ति न, तत्र प्रथमा एकवचन विवक्षायां शिव सु अनुबन्धलोपे शिव स तस्य सजुस शब्दस्य अथवा पदान्तस्य, त्वरि पदान्तस्य अस्ति स, तस्य स्थाने किं भवति? रु भवति अनुबन्धलोपे शिव र अर्च्यः। अत्र अतोरोरप्लुतादप्लुते शिव र अर्च्य अस्ति, अप्लुतादत् परस्य रोः उः स्यात्,
अत्र अप्लुत प्लुत भिन्न अकारात् परं यत् रेफः सः कथं कीदृक् रेफः भवेत् इति चिन्तनीयमस्ति। तत्र रु सम्बन्धी एव रेफः, न तु भिन्नम्। तत्र एवं चिन्तनीयं भविष्यति रु सम्बन्धी, अर्थात् सज्जसो रु इत्यनेन रु कृते सति यः रु आगच्छति तद् स्थाने एव तादृक् रोः उः स्यात्, तस्य उ भवति, उकारादेशः भवति। अत्र एवं चिन्तनीयम्। अतो अप्लुतादतः परस्य रोः उः स्यात् अप्लुतेति अकारात् परं सामान्यतया एवं चिन्तनीयं। ह्रस्वकारात् परं यः रु तत् स्थाने उ भवति, यदि ततः परमपि अकारः भवति, प्लुत भिन्नः अकारः भवति। अति परतः शिवोर्च्यः। तो शिव रु अर्च्यः अत्र किं भवति? अत्र एवं चिन्तनीयम्। अत्र यद्यपि शिव अर्च्यः अत्र उकारे कृते सति आद्गुणः इति सूत्रेण गुणे कृते सति शिवो अर्च्यः भविष्यति। शिवो अर्च्यः भविष्यति। अत्र किं चिन्तनीयम्? अत्र पूर्वरूपे कृते सति, तत्र पूर्वरूपे कृते सति शिवोर्च्यः इति सिद्धम् इति रूपं सिद्ध्यति। अनेन प्रकारेण अतोरोरप्लुतात् अप्लुते अस्य सूत्रस्य सामान्यतया अतः अतोरोः अप्लुतादप्लुते न प्लुतः इति अप्लुतः, तस्मात् अप्लुतात् तस्मिन् अप्लुते परे। एवं चिन्तनीयम्। तो अप्लुत से अप्लुत परे रहते इन दोनों के बीच में जो रेफ अर्थात जो रू का रा, रू संबंधी रा होना चाहिए। जैसे सस जुसो रू इसी सूत्रेण ऋत्वं भवति, तादृक् यदि रेफा भवति तत् स्थाने उ भवति। अनेन प्रकारेण शिवोर्च्यः इति रूपसिद्धिः। अग्रिमं सूत्रमस्ति हसि च। हसि च तथैव अस्ति शिवो वन्द्यः। अस्य रूपसिद्धिः कथं? शिव अस्ति, शिवः प्रथमान्तमस्ति, प्रथमैकवचन विवक्षायां सु आगच्छति अनुबन्धलोपे। शिव सस्जुसोरु इति सूत्रेण सकार स्थाने ऋत्वे कृते अनुबन्धलोपे शिव र वन्द्यः इति। तो शिव र वन्द्यः अत्र सूत्रम् आगच्छति अतोरोरप्लुतादप्लुते। तो शिवो वन्द्यः अत्र एवं चिन्तनीयम्। यदि वस्तुतः शिवो वन्द्यः अत्र शिव स वन्द्यः है, अत्र ऋत्वे कृते शिव र वन्द्यः हो गया, अत्र किं भविष्यति? तो शिव र वन्द्यः इस स्थिति में अत्र एवं चिन्तनीयम्। अतोरोरप्लुतादप्लुत से उत्व संभव नहीं है। अतः किमर्थम्? अतो हि परम अकारः नास्ति, रेफात् परम अकारः नास्ति। अतः सूत्रम् आगच्छति हसि च। किम् आगच्छति? हसि परतः हस् प्रत्याहारे वकारः अस्ति वन्द्यः इत्यत्र, अतः हसि परे तत्र किं भविष्यति? हसि च इति सूत्रेण किं भविष्यति? रेफस्य उत्वं भविष्यति। तो शिव उ वन्द्यः आद्गुण इति सूत्रेण गुणे कृते शिवो वन्द्यः इति रूपसिद्धिः। शिवो वन्द्यः। अग्रे आगच्छति सूत्रम् भो भगो अघो अपूर्वस्य योषि। भो भगो अघो अपूर्वस्य योषि। तो भोस भगोस और अघोस इति अस्ति। तो भोस भगोस अघोस, तो भो संबंधी एतत् पूर्वस्य रोर्यादेशः स्यात्। अत्र एवम् अस्ति एतत् पूर्वस्य। तो भोश्च भगोश्च अघोश्च, तो एवं और अस्च
एवं चिंतनीयं भोश्च भगोश्च अघोश्च और अश्च। तो इति इतरेतर द्वन्द्वः अस्ति तत्र। भो भगो अघो आह, भोश्च भगोश्च अघोश्च अश्च इति भो भगो अघो आह। और भो भगो अघो आह पूर्वं यस्मात् स भो भगो अघो अपूर्वः, तस्य भो भगो अघो अपूर्वस्य यह असि, यह असि। तो तस्य, तो यह असि रोह सुपीति रोह, तो भोस पूर्वक रो रू, अघोष पूर्वक रू, और अघो अभगोष पूर्वक रू, और अपूर्वक जो रू उसके स्थान में यादेश होता है। ये यादेश है, रोर्यादेश, रू के स्थान में या करने वाला सूत्र है। तो एतत् पूर्वस्य रोर्यादेशः स्यात्, परम अत्र रू इति संबंधी एव रेफा भवेत्, अन्यथा न भवेत्। तो रूः यत् यकारादेशः भवति रू स्थाने, रेफस्य स्थाने, रू संबंधी या रेफः तस्य स्थाने एव भवति। अतः यथा प्रातर अस्ति अव्ययस्य, तथा स प्रातर इत्यत्र रू इत्यस्य रू संबंधी नास्ति रेफः इति चिन्तनीयम्। रू संबंधी यह रेफ तत् स्थाने एव यरोर्यादेशो भवति, अन्यत्र न भवति इति यत्र विशेष रूपेण चिन्तनीयम्। अस् के परे होने पर भो, अस् के परे होने पर भो संबंधी, भगोस संबंधी, अघो तथा अवर्ण पूर्व वाले रू के स्थान में यकार आदेश होगा, रू के स्थान पर होगा। तो भोस भगोस इति शान्ताः सर्वे, अत्र भोस इति शान्तम्, भगोस इति शान्तम्, अघोस इति शान्तम्। तो अत्र किमस्ति, एते सर्वे निपाताः सन्ति, शान्त निपाताः चादिगणे पठिताः सन्ति, एवं चिन्तनीयम्। तो अत्र चादयो सत्त्वे इति सूत्रेण निपात संज्ञा और स्वरादि निपातम् अव्ययम् इत्यनेन अव्यय संज्ञा, ये स्वरादयः भवन्ति तथा च निपाताः भवन्ति, तेषाम् अव्यय संज्ञा। और अस्य भोस् भगोस् अघोस् इति शान्ताः तत्र चादयो सत्त्वे इति सूत्रेण अद्रव्यार्थवाचिनः सन्ति। लिंग संख्यान्वयित्वं द्रव्यत्वं, तो अत्र द्रव्यत्वं न भो इति किमपि न कथयति, परं वाक्यप्रयोगः यदा भवति तदा भिन्नं, सामान्यतया नास्ति। यथा चादयो सत्त्वे इति सूत्रेण निपात संज्ञायां सत्यां चादयो स्वरादि निपातम् अव्ययम् इति सूत्रेण अव्ययत्वम्, अथ शान्ताः इमे सर्वे विद्यन्ते। तत्र किं भवति, भोस् भगोस् और अघोस् इत्यत्र किमस्ति, सकार के स्थान है ना, भोस् इति सकारस्य स्थाने, अघोस् भोस् भगोस् अघोस् इति सकारस्य स्थाने सस्जुषो रुः इति सूत्रेण रुत्वे कृते, सस्जुषो रुः इति सूत्रेण किं भवति, सस्जुषो रु इति सूत्रेण अत्र सकारस्य पदान्तमस्ति, अतः तस्य स्थाने, सकारस्य स्थाने रुत्वे कृते अनुबन्धलोपे रु इति रेफे कृते तत्र सूत्रम् आगच्छति। भो र है ना, सूत्र किं तत्र करणीयं, देवा इह, भो भगो इति न, तो देवा इह पूर्वं तो अत्र वाक्यं पदम् आगच्छति, अस्य रूपस्य सिद्धिः करणीया। तो पूर्वं नो चेत् देवा इह एवम् अस्ति चेत्, अत्र एवं चिन्तनीयम् अस्ति चेत् देवा इह, तो देवास इह, देवाः अस्ति न, तत्र सकार बहुवचने अपि वयं कुर्मश्चेत् देवा इह, देवास अस्ति, तो जस् इत्यस्य अस अस्ति न, तो तस्य अपि देवास इति कृते सति सकारस्य ऋत्वे विसर्गे देवाः इह,
अथवा सकारस्य ऋत्वे कृते देवा इह अस्ति। अत्र ऋत्वे कृते सस्जुषोरु इति सूत्रेण ऋत्वे कृते अनुबन्धलोपे देवा र इह अस्ति। तो अत्र किं भवति? अत्र रेफस्य किं भवेत्? तो भो भगो अगो अपूर्वस्य योसी। तो भो संबंधी, भगो संबंधी, अघो संबंधी और अपूर्वक जो रेफ उसको अस परे रहते रोर्यादेश होता है। तो अत्र किमस्ति? अपूर्वक अस्ति, देवास अपूर्वक अस्ति और अस् प्रत्याहारी वर्ण अस्ति इह। इकारः अस् प्रत्याहारे आगच्छति, अतः सकारस्य स्थाने ऋत्वे कृते तस्य रेफस्य स्थाने रोर्यादेशे कृते तो देवा य इह अस्ति। तो देवा य इह अस्ति तर्हि अत्र किं भविष्यति? तो देवा य इह अस्ति। तो यदि वर्ण सम्मेलनं क्रियते चेत् देवा इह यकारस्य उपरि इकारः आगच्छति, देवा इह। नो चेत् हलि सर्वेषां किमस्ति सूत्रं? हलि सर्वेषां भो अघो अघो भो भगो अघो अपूर्वस्य यस्य लोपः स्यात् हलि। भो पूर्वक, भगो पूर्वक, अघो पूर्वक और अपूर्वक जो या हो उसका लोप होता है हल परे रहते, हल प्रत्याहारी वर्ण हो अर्थात व्यंजन होने पर। तो देवा इह अत्र किं भविष्यति? तो अत्र न भवति। यदि यकार लोपः भवति चेत् तो देवा इह, न भवति चेत् देवा इह इति चिन्तनीयम्। तो देवा इह तत्र हलि सर्वेषाम् इति सूत्रेण तो यकार लोपः न भवितुमर्हति, यतोहि अत्र तो अच् अस्ति, एवं चिन्तनीयम्। तर्हि अत्र किं भविष्यति? तत्र अस्ति न पूर्वं सूत्रमासीत् लोपः शाकल्यस्य। शाकल्य के मत में जो या होता है यवयोः लोपः स्यात्। तो लोप शाकल्यस्य से या का लोप करने पर यहाँ किं भवति? अत्र किं जातं? देवा इह इति सामान्यं जातं, परमत्र एवं चिन्तनीयं यद देवा इह इति स्थितिः अस्ति, अत्र आद्गुण इति सूत्रेण गुणमपि भवितुमर्हति, परम् एवं न। यतोहि एतत् सूत्रं लोपशाकल्यस्य सूत्रं त्रिपादी सूत्रम् और आद्गुणः इति सूत्रं सपादी सूत्रम्। अतः सः या लोपं न पश्यति, अतः तत्र एवं न भविष्यति। यदा या लोपः भवति तर्हि देवा इह अत्र गुणस्य प्राप्ति न भविष्यति और नो चेत् देवा इह इत्येव सिद्धम्। अत्र भो भगो अघो पूर्वस्य योषि। अत्र भो संबंधी उदाहरणं पश्यतु। भो देवाः, भोस् देवाः, सकारान्तम् अव्ययमस्ति। अत्र किं भविष्यति? भोस् देवा। अत्र सकारस्य स्थाने सज्जुषोरु इति सूत्रेण किं पदान्त सकार अस्ति, सजुस् शब्दस्य नास्ति, अत्र पदान्त सकार अस्ति। अतः सकारस्य स्थाने किं ऋत्वे कृते अनुबन्धलोपे भो र देवा अत्र सूत्रम् आगच्छति। भो भगो अगो अपूर्वस्य योषि। भो पूर्वक जो रु उसको तस्य स्थले रेफस्य स्थाने किं भविष्यति? या भविष्यति, रोर्यादेशः भविष्यति। अतः तत्र भो देवा अत्र किं हलि सर्वेषाम् इति सूत्रेण यकारस्य हलि सर्वेषां भो भगो अघो अपूर्वस्य यस्य लोपः स्यात् हलि। तो हल परितः लोपः भविष्यति चेत् भो देवा। अत्र विकल्पेन नास्ति। लोपशाकल्यस्य इति सूत्रेण यकार लोपः विकल्पेन भवति। अतः तत्र रूपद्वयम् देवा इह और देवा इह। परम अत्र तथा नास्ति। हलि सर्वेषां मते भवति लोपः। तो भगो देवा, भगो नमस्ते, अघो याहि, भगो नमस्ते। अत्रापि भगोस् इति शान्तम् अव्ययमस्ति। तस्य सकारस्य स्थाने सज्जुषोरिति रुति सूत्रेण ऋत्वे कृते अनुबन्धलोपे भो भगो अघो अपूर्वस्य योषि इत्यनेन रेफस्य स्थाने यकारादेशे यान्तम् एव भवति यकारादेशः। तस्य हलि सर्वेषाम् इति सूत्रेण
लोपे कृते भगो नमस्तेति सिद्धम् अघो याहि तथैवस्ति अघोसिति शान्तम् अव्ययपदम् सकारस्य सज्जुसोरु इति सूत्रेण ऋत्वे अनुबन्धलोपे अघो र याहि भो भगो अघो अपूर्वस्य योषि इति सूत्रेण तत्र किं भवति रोर्यादेशे कृते हलि सर्वेषाम् इति सूत्रेण नित्यं यकारलोपे कृते अघो याहि इति रूपं सिद्धम्। अग्रे सिद्धि अस्ति रूपमस्ति अहरहः अहर्गणः। अत्र किं भवति अहन् अस्ति अहन् अहः तो सूत्रम् आगच्छति अत्र रोसुपि किमस्ति सूत्रं रोसुपि रोः सुपि तो रोसुपि रः इति प्रथमान्तं रोसुपि अत्र रः इति प्रथमान्तम् असुपि इति सप्तम्यन्तं द्विपदम् इदं सूत्रम्। तर्हि अस्य अर्थः अस्ति अहन् से अहन् की षष्ठी विभक्ति में विपरिणाम करके अनुवृत्ति अत्र भवति रोसुपि अत्र अहन् तु नास्ति परम् अहन् की अनुवृत्ति अत्र भवति तो अस्य अर्थः एवं भवति अहन् शब्द के अंत्य नकार के स्थान में रेफ आदेश होता है किंतु सुप परे न हो तो रो असुपि न सुपि परतः सुप परे न होने पर अहन के नकार को रेफ आदेश होता है रोसुपि एतत् अस्य अभिप्रायः। तो रोसुपि अत्र किं करणीयम् अत्र अहन् अस्ति किमस्ति अहन् अस्ति अत्र अहन् अहः इति दशायाम् अहन् अहः अस्ति और नकारस्य स्थाने रेफः रोसुपि इति सूत्रेण क्रियते तो अहन् अहः अस्ति तो अहन् शब्दस्य स्पष्ट निर्देशः अस्ति अत्र अन्नो रेफादेशो न तु सुपि अहन् के ना को रेफादेश होता है अहन् इति इत्यत्र नकार स्थाने रेफादेशे कृते अहन् अहर् अहः इति भवति तर्हि रेफस्य ऊर्ध्वगतिरेव भविष्यति अथवा नैव न भविष्यति कथं यतोहि अग्रे स्वरः अस्ति अहर् अहन् अहः अस्ति तो अहन् अत्र नकारस्य स्थाने रेफे कृते रेफे अकारः आगच्छति चेत् अहरहः इति रूपसिद्धिः अहरहः कथम् अत्र अहन् शब्दः अहर इति जायते तर्हि एवम् अस्ति रोसुपि इति सूत्रेण नकारस्थाने रेफे कृते अहरः इति सिद्ध्यति अनेनैव प्रकारेण अहर्गणः अपि पश्यन्तु अहन् गणः अत्र रोसुपि इति सूत्रेण अन्नो रेफादेशो न तु सुपि सुपि अत्र नास्ति अतः अहन् गणः अस्ति नकारस्य स्थाने रोसुपि इति सूत्रेण रेफे कृते अहर गणः अत्र स्वरः नास्ति अतः रेफस्य ऊर्ध्वगमनं भविष्यति अहर्गणः उपरि तिष्ठति तो अहर्गणः इति रूपसिद्धि अनेनैव प्रकारेण रोरि रोः रि पश्यन्तु रेफस्य रेफे परे लोपः कीदृग रेफस्य लोपः भविष्यति इति चिन्तनीयम् रोः रि अत्र चिन्तनीयमस्ति रोः रोरि रोः रः इति षष्ठ्यन्तम् रि इति सप्तम्यन्तम् रो रि रः अस्ति तत्र रः इति षष्ठ्यन्तं रि इति सप्तम्यन्तं द्विपदमिदं सूत्रं ढोढे लोपः इति इत्यस्मात् सूत्रात् लोप इति पदस्य अनुवृत्तिः भवति तो रेफ के परे होने पर पूर्व रेफ का लोप होता है तो रेफ के परे फलता दो रेफ अर्थात दो रेफ होंगे तभी इस सूत्र की प्रवृत्ति होगी तो दूसरे रेफ के परे होने पर प्रथम रेफ का लोप होता है ये अनेन सूत्रेण एतत् क्रियते रेफस्य लोप विधायकम् एतत् सूत्रम् तो रेफे परे पूर्वरेफस्य लोपः भवति अनन्तरं सूत्रम् आगच्छति ढ्र लोपे पूर्वस्य
दीर्घोणः, ढ्र लोपे पूर्वस्य दीर्घो णः। तो ढ्र लोपे अत्र किं चिन्तनीयं? ढकार ढ्र लोपे पूर्वस्य दीर्घो णः, अत्र अस्ति ढ च र च, ढ च र च ढ्रौ इतरेतर द्वन्द्वः। तो ढ्रौ लोपयतीति ढ्रलोपः। तस्मिन् ढ्रलोपे सप्तम्यन्तं पूर्वस्य षष्ठ्यन्तं दीर्घः इति प्रथमान्तम् अणः इति षष्ठ्यन्तम् अनेकपदमिदं सूत्रम्। ढ च र च, तो ढ च र च ढ्रौ, और ढ्रौ किमस्ति तत्र? ढ्रौ इति ढ्रौ लोपयति इति ढ्रलोपः। तो ढ का और रा का द्वयोः वर्णयोः अनेन सूत्रेण लोपः क्रियते। परम् अत्र चिन्तयन्तु, ढ रेफयोर लोप निमित्तयोः, ढ और रेफ के जो लोप के जो हेतु हैं, ढ और रेफ के लोप के जो हेतु हैं, उनके पूर्व अण का, पूर्व जो अण है, अर्थात अत्र पूर्वणकारेण एव अण गृह्यते, तत् चिन्तनीयम्। अत्र पर्णकारेण न गृह्यते, पर्णकारेण तो तत्र अणुदित्सवर्णस्य च प्रत्ययः इत्यत्रैव। अत्र पूर्वणकारेण, पूर्वणकारेण इत्युक्ते आ इ अयुण्। तो पूर्वम यह ढ और रा के जो लोप के जो निमित्त हैं, जो हेतु हैं, कारण हैं, उससे पूर्व जो अण उसको दीर्घ होता है। इति सूत्रस्य भावार्थः। ढकार और रेफ के लोप होने में निमित्त भूत वर्ण रेफ और ढकार के परे होने पर पूर्व अण को दीर्घ होता है। ढ और रा का जिनके कारण लोप हुआ है, ऐसे ढ और रा यदि परे हों तो उनसे पूर्व जो अण होगा, यानी अ ई उ, कोई भी तीन वर्ण में से होंगे, उनको दीर्घ होगा। तत्र दीर्घ भविष्यति, तत्र दीर्घो भविष्यति, पूर्वस्य अणः दीर्घः। तो अत्र किमस्ति चिन्तयन्तु, पुनारमते। तो अत्र अस्ति किं? पुनर्रमते। किमस्ति? पुनर्। तो पुनर् इत्यत्र किमस्ति? यद्यपि पुनर्रमते अस्ति न, तो पुनर्रमते इत्यत्र रेफस्य किं भवेत् इति चिन्तनीयम्। तो पुनर्रमते अत्र किमस्ति? पुनर् इति। तो पुनर्रमते इत्यत्र रेफस्य रेफे परे किं सूत्रमासीत्? पुनर्रोरी। किमस्ति? रोरी। रोरी सूत्रेण पुनरिति रेफस्य परे, रेफस्य रेफे परे लोपः। तो पश्चात् यदि रेफः अस्ति तर्हि पूर्वरेफस्य लोपः। तो पुनर्रमते इति नकारोत्तरवर्ती नकारस्य, नकारात् परम् अकारः, अकारात् परं यः रेफः, तस्य रेफस्य लोपो भवति। तो पुनर्रमते इत्यत्र लोपे कृते पुनर्रमते इति जातम्, पुनर्रमते इति जातम्। सूत्रमागच्छति, ढ्र लोपे पूर्वस्य दीर्घोणः। ढ और रेफ के लोप में जो हेतु अर्थात ढ और रा ही है, तो उनसे पूर्व जो अण उसको दीर्घ होता है। तो पुनर्रमते में रा लेप लोप में हेतु था रमते का र, अतः रमते का रा परे होने पर जो पुनः में जो ह्रस्व आकार है, उस आकार को दीर्घ हो जाएगा। तो पुनारमते इति रूप सिद्धि। तथैव हरिर रम्यः अत्र रोरी इति सूत्रेण रेफस्य लोपे कृते पुनः ध्रलोपे पूर्वस्य दीर्घोणा इति सूत्रेण पूर्व अणः इत्यस्य पूर्व अकारस्य पूर्व इकारस्य अ इ उ त्रयो वर्णाः सन्ति अण प्रत्याहारे। तो इकारस्य दीर्घे कृते हरि रम्यः। तथैव शम्भुर राजते रेफस्य लोपे कृते तत्र
रोरि इत्यनेन रेफस्य लोपे कृते ढ्र लोपे पूर्वस्य दीर्घोणा इति सूत्रेण दीर्घे कृते सम्भूराजते। अब अत्र आगच्छति अणः किमर्थम्? अत्र अण इति पाठः किमर्थं ढ्रलोपे पूर्वस्य दीर्घोणा इति सूत्रे अण इति किमर्थं पठितम् इत्यस्य आवश्यकता एव नास्ति। पूर्वस्य दीर्घः भविष्यति तर्हि अत्र आगच्छति त्रिढः व्रीढः। अत्र त्रिः धातु अस्ति और व्रीह धातु अस्ति। यक्ता प्रत्यये कृते त्रिहत्ता और व्रीहत्ता। होढा इति सूत्रेण हस्य ढकारे कृते तो त्रिढत्ता और त्रिढ व्रीढत्ता। जसस्तथोधोधः तत्र किं भविष्यति? तकार थकार तथोः तकार थकारयोः स्थाने धः भवति। तो अत्र तकार स्थाने ध भविष्यति। तो त्रिढ ढ तो ध भविष्यति। धकारस्य ष्टुत्वेन धकारस्य ष्टुत्वेन ढकारे कृते अर्थात तस्य ढकारस्य ष्टुत्वेन धकारस्य स्तोष्टुनाष्टु इति सूत्रेण ष्टुत्वेन ट ठ ड ढ इति ढकारे चतुर्थवर्णस्य स्थाने ढकारे कृते त्रिढा वृढा इति रूपसिद्धिः भवति। अत्र किमस्ति? तो त्रिहढा अत्रापि किमस्ति? त्रिहढा। तो अत्र किमस्ति? अत्रापि तथा अण अस्ति। तो ढ्रलोपे पूर्वस्य दीर्घोण तो ढ अत्रापि तत्र त्रिढढा अस्ति। तत्र ढकारस्य लोपः अत्रापि जातः पूर्वढकारस्य लोपे कृते। तो त्रिढा इति अस्ति। पर ढकार लोप निमित्तक ढ परे रहते अण को पूर्व को वृद्धि पूर्व को दीर्घ हो ऐसी अगर प्रवृत्ति अण ना कहते तो री को जो त्रिड में और वृड में जो री है इसको भी वृद्धि होने लग इसको भी दीर्घ होने लगता। वह अपेक्षित नहीं है। अतः अण कहने से यहाँ त्रिडा और वृढ़ा में दीर्घ की प्राप्ति नहीं हुई। तो त्रिढ़ वृढ़ा जो बनाया अत्रापि तथैव स्थिति आसीत्। यहाँ अत्र ढोढे लोपा इति सूत्रेण ढकारस्य लोपः भवति। यतोहि व्रीह धातोक्ता प्रत्यय कृते सति व्रीहत्ता होढा इति सूत्रेण हस्य ढत्वे कृते तकारस्य जसस्तथोधोधा इत्यनेन धकारे कृते ष्टुत्वेन धकारस्य ढकारे कृते तो त्रिढ ढ इति अस्ति। तो ढोढे लोपा इति सूत्रेण ढकारे परे ढकार पूर्व ढकारस्य लोपः। तर्हि लोपे कृते ढ्र लोपे पूर्वस्य दीर्घोणा इति सूत्रेण पूर्वस्य दीर्घत्वं दीर्घ प्राप्ति अस्ति प्रवृत्ति अस्ति। परम अण इति उक्ते अणः अण परतः एव अणः स्थाने एव दीर्घो भवति। ढ पूर्वं यः अण अ इ उ एते एव त्रयः। तो अण उक्ते तत्र री नास्ति। अतः त्रिडा वृडा अत्र दीर्घ प्राप्ति न भवति। त्रिडा वृडा यदा विष्टमस्ति तत् सिद्धम्। तथैव अग्रे यामः मनोरथ मनसरथः। तो मनसरथः अत्र किमस्ति? तो अत्र मनसरथः तो मनसरथः इति मनोरथः इति अस्ति। तो मनोरथः इत्यत्र किं भवति? मनसरथः इत्यत्र सस्जुसोरु इति सूत्रेण ऋत्वे कृते अनुबन्धलोपे कृते मनरथः। अत्र हसि च इति सूत्रम् आगच्छति। हसि परतः उत्वं भवति। उत्वे प्राप्ते परम यदा उत्वम् आगच्छति तदैव रोरि इति आगच्छति। हसि च इति आगत्य कथयति उत्वं भविष्यति परम रोरि आगच्छति तो मन रथः कथयति रेफस्य रेफे परे लोपः। रेफे परे पूर्व रेफस्य लोपः इति। अत्र मन रथ इत्यत्र हसि च इत्यनेन उत्वप्राप्तिः रोरि इत्यनेन किम् अस्ति? रेफस्य लोपः भवेत्।
इति उभयोः सूत्रयोः समानं समय सहैव प्राप्तिः। किं करणीयम्? तर्हि सूत्रमागच्छति विप्रतिषेधे परं कार्यं। किमस्ति सूत्रं? विप्रतिषेधे परं कार्यं, तुल्यबलविरोधे परं कार्यं स्यात्। तुल्यबलविरोधे परं कार्यं स्यात्। तो परं कार्यं किमस्ति अत्र? तो परं तो अत्र रोरी अस्ति। रोरी अस्ति अष्टमध्यायस्य तृतीयपादस्य चतुर्दशसूत्रम्। अर्थात् त्रिपाद्यन्तर्गतम् आगच्छति रोरी, परसूत्रमस्ति। अथ च हसि च इति किमस्ति? हसि च अस्ति चतुर्थाध्यायस्य। तो तुल्यबलविरोधे परं कार्यं स्यात्। एष नियमः समापतितः। तुल्यबलविरोधसम्बन्धी यत् कार्यं समानमस्ति। यतोहि हसि च इत्यस्यापि अन्यत्र प्रवृत्तिः जाता पूर्वमेव। अन्यस्मिन् प्रयोगे हसि च इत्यस्य प्रवृत्तिः अभवत्। हसि च इति सूत्रेण पूर्वम् अस्माकं शिवो वन्द्यः इत्यत्र अस्य प्रवृत्तिः सञ्जाता। तथैव रोरी इत्यस्यापि, रोरी इत्यनेनापि कार्यं कृतं। पुनारमते हरिरम्यः, उभयोः सूत्रयोः अन्यत्र प्रवृत्तिः अपि जाता। अतः तुल्यबलविरोधम् अस्ति, यतः परकार्यं स्यात्। तो परकार्यं स्यात् चेत् रोरी इत्यनेन मन रथात्र रेफलोपः भवेत्, रेफलोपो भवेत् इति सिद्ध्यति। परन्तु तुल्यबलविरोध इति धिया यत् अत्र किमस्ति? अत्र एवं चिन्तनीयम्, यत्र सिद्ध और असिद्ध, अत्र आगच्छति सूत्रं पूर्वत्र सिद्धं, पूर्वं प्रति परं शास्त्रम् असिद्धम्। तो यत्र सिद्ध असिद्धत्वं भवति, यहाँ सिद्धि और असिद्धि की बात, वहां की बात तुल्य बल विरोध है क्या? अवकाशयोः एकत्र प्राप्तिः तत्र भूराजते इत्यत्र जाता। तथैव हसि च इत्यस्यापि प्रवृत्ति शिवो वन्द्या इत्यादि प्रयोगे जाता। अतः अन्यत्र अन्यत्र लब्धावकाशयोः, दोनों ने अपने अपने अन्यत्र कार्य किए हैं। ऐसा नहीं है कि किसी की बह्यर्थ्यापत्ति हो जाए। सूत्रम निर्मितम आगतम परम तस्य कुत्रापि उपयोगः एव न स्यात् इत्यपि तथा नास्ति। उभयोः तत्र सामर्थ्यम् अन्यत्र अन्यत्र जातं दृष्टम् अस्माभिः। तो अन्यत्र अन्यत्र लब्धावकाशयोः एकत्र प्राप्तिः तुल्यबलविरोधः। अत्र मनररथा इत्यत्र हसि च इत्यस्यापि प्राप्ति तत् एकस्मिन्नेव स्थाने रेफस्य उत्वं करोति। रोरी अत्र तुल्यबल, अतः तो एवमस्ति। अत्रासित् पूर्वाध्यायी सूत्र एकत्र एक साथ लगने के लिए जहां प्रयुक्त होते हैं, वहां पूर्वत्रा सिद्धम के त्रिपादी असिद्ध होकर वापस चला जाता है। अतः तो जो सिद्ध और असिद्ध की जो प्रक्रिया है, वहां पर ये प्रतिषेधे परम कार्यम स्वीकार्य नहीं है। यहाँ तो पूर्व देखा जाए तो अतः त्रिपादी के प्रति त्रिपादी सपादी की दृष्टि में त्रिपादी असिद्ध त्रिपादी है। सपाद सप्ताध्यायी का सूत्र है से
था मैं लेप को उत तो ही होगा ये नियम। पूर्व रोरी इत्यस्य असिद्धत्वात्, पूर्वत्रा सिद्धम के नियम के अनुसार रोरी की असिद्धता हुई। रोरी सूत्र के असिद्ध होने से यहाँ हसीचा से उत्त होगा। तो मन ऊर आदगुणा कोर नए समासे हो ककार रहित एतत और तत् शब्द को यहाँ केवल दो ही शब्द पकड़ने हैं, एतत और तत्। तत् एतत, तत् दूर निमित्तम, एतत् समीप निमित्तम। तो एतत तत् हो, इन दोनों शब्दों के ही यहाँ फोकस किया गया है। रूपेण एतत् तदोः इतरेतर द्वन्द्वः, एतच्च तच्च, एतत् तदौ, एतच्च तच्च इति एतत् तदौ द्वन्द्वः। सोर्लोपः सुलोपः इति षष्ठी तत्पुरुषः। सोः अनय समासे नए तत्पुरुष ययोः षष्ठ्यन्तं मान्तम् अकोः इति षष्ठ्यन्तं अकच भिन्न अककारयोः एतत्तदोः। अकच भिन्न जो एतत् और तत् उनके परे जो सु उसका लोप होता है अनय समासे, जब क्या ना हो से अनय में एतत् समास से संबंधी ना हो तब। तो अत्र किमस्ति प्रयोगः, विष्णुः अस्ति अत्र, एष विष्णुः अत्र, एषता प्रथम तत्र सूत्रम् आगच्छति। एतत् तदोः सुलोपो कोर नय समासे, अकच भिन्नम् अस्ति, नय समासः अपि नास्ति, अतः लोपे कृते एष विष्णुः, तत्र किमपि नास्ति। फलं हल प्रत्याहारी वर्णः तर्हि उच्यते एष को रुद्रः। एष को रुद्रः अत्र एतत् शब्दे ककार भिन्नं नास्ति, ककार रहित सहितम् अस्ति, अस्ति। अतः किं भविष्यति अत्र, एषक सुरुद्रः सस्य ऋत्वे विसर्गे उत्वे सस्य ऋत्वे कृते तस्य उकारे कृते एष को रुद्रः हसिच इत्यनेन उत्वे अत्र सुलोपः न भवति। अनय समासे इति किमर्थम्, तो असः शिवः, असः अत्र शिवः, शिवः तो असस् शिव अस्ति, न अस् इति अस्, तो अत्र अतः असः शिव सुलोपे न जाते सति अत्र सस्य ऋत्वे विसर्गे, तो नए समास में ही, नए समास में नहीं होता है। तत्र नए समास से तत्र सुलोप यहाँ अर्थात असस्यवः अत्र सस्य ऋत्वे विसर्गे कृते अग्रे असस्यव हलि किम, हलि परर्थम लोपो कोर नए समासे हलि, तो परतः इति किमर्थम, तर्हि अत्र सोत्र अत्र अत्र सु अस्ति, अत्र सुलोपो न जाता, हलि परता एव सुलोपो भवति। अत्र तो किमस्ति, अत्र अस्ति, स्वरः अस्ति, हलि नास्ति, अतः अत्र सुलोपः
किमस्ति एष सस्य ऋत्वे रेफस्य हसि चैतन्येन अस्ति एषः सु अस्ति एष उ अत्र तत्र किं भवति तत्र एष उ गुणे कृते एषो की पादश्चेल् लोपे सत्येव पूर्येत किमस्ति यत्र सोचि लोपे का होने की होती है का लोप होगा कब स्वर परे रहते यदि पाद देखिए अस्माकं क्षेत्रे जगति छंदसां बहु महत्वम् अस्ति होता है लोपे चेत् पादपूर्णं मध्ये व्यवधानम् आगच्छति चेत् पादपूर्णं तत् शब्द के सु का लोप होगा यदि आपके छंदो भंग की दृष्टि से कोई सुधार अपेक्षित है ऐसी स्थिति में तद कब जब अच परे हो तो सैस कर्णो महादानी महाबलः तत्र छंद शास्त्र निमित्तमेव महर्षि पाणिनिना योः सूत्र तत्रैव तथा सर्वेषां निमित्तम् अस्ति परं वैशिष्ट्येन छंद निमित्तमेव सोचि लोपे चेत् पादपूर्णम् इति सूत्रस्य अनेन ज्ञायते यति अनेन ज्ञायते यत् छन्दसां महत्त्वे अतः सैषा किमस्ति स एष दासरथी अस्ति अत्र वृद्धि एतत् लोपो कोरनय समासे अनेन स एष हल् परि सर्वं भवति अत्र तु तथा नास्ति स सु एष अस्ति तथा लोपे कृते यदि अत्र लोपः भवति अनेन सोचि लोपे चेत् सूत्रेण तस्य लोपे कृते सति अनन्तरं एष परं गुणं प्रक्रिया भवति चेत् तदा तो भिन्नम् एतत् सोचि लोपे चेत् पादपूर्णम् इति सूत्रेण सु इत्यस्य समग्रतया लोपः भवति चेत् तत्र स एष अत्र वृद्धि भविष्यति सैष दासरथी रामः नो तथा सिद्धत्वम् असिद्धत्वम् आयास्यति कथं तत्र अत्र वृद्धिकरणार्थम् अत्र पुनः संधि भवेत् इत्येतदर्थं सुलोपस्य रामः अत्र अनेन प्रकारेण यदि ऋत्वं यत्वं क्रियते चेत् तदा वृद्धि कथमपि पूर्णमिति सूत्रेण सुलोपे कृते सति निर्बाधरूपेण तत्र वृद्धि भविष्यति अनेनैव प्रकारेण सैष दासरथी छंद निमित्तम् एतत् सूत्रं वैशिष्ट्येन तत्र वैशिष्ट्येन पठितं पाणिनिना सैष दासरथी रामः सैष राजा युधिष्ठिरः सैष कर्णो महादानी सैष भीमो महाबलः अनेन प्रकारेण विसर्ग संधि विषये एतत् सर्वं वैशिष्ट्येन प्रतिपादितम् इदानीम् अद्य मन्ये तत्र अस्माकं संपर्क प्रक्रिया विशेषरूपेण बाधिका वर्तते वारं वारं आगच्छति गच्छति यतोहि क्षणिकम् इदं सर्वं यान्त्रिकं
वृत्तं विद्युदेव वर्तते मन्ये। अस्तु तावत् अस्माकं तावत् यथा आसीत् तत्सर्वेन प्रकारेण छन्दविषये पाणिनिना या प्रक्रिया विहिता, यत् समर्थनं दत्तं चिन्तनं तदपि समादरणीय एव। सर्वेभ्यो अद्य अस्य अभिनव प्रशिक्षण कार्यक्रमस्य सत्रे चर्चासत्रे सर्वेषाम् अभिनन्दनानि, हार्दम् अभिनन्दनानि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः।